नमो ज्येष्ठाय नमः श्रेष्ठाय नमो नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो नमो श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातो कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्यानन्तरायाय सर्वस्तोमोद्यरात्र उत्तममहर्भवति सर्वस्याप्त्यहनीयसे च नमो दक्षेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च पूज्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय च उपकरणाय च नमः आचार्याय च आचार्याय च नमः शिष्याय च भेद्याय च नमः सकत्याय निर्दिश्य मया सर्वान् नमयामहे ओम पृथिवे स्वाहा पृथिवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ओम नमो भगवते रुद्राय विष्णवे मृत्युवे स्वाहा सदाशिवोम ओम आशा आसेयं यजमानोऽसौ आयुराशाय नमो देवेभ्यः राजाय प्रदक्षिणायिने नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातो कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्यानन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृति ओम रुद्रावसवस्समिन्धतां पुनर्ब्रह्माणो वसुनेत यज्ञैः धृतेन त्वं तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः श्रीवत्सस्वमायुष्यमारोग्यमाविधाच्छोपमानं महीयते धनं धान्यं पशुं भोगीर्तिलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रियैः प्रतिष्ठति